जगन्नाथ कंठशोभित कौस्तुभः पद्मनाभो वेदागर्भश्चन्द्रसूर्य विलोचनाः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धु कृपाळु जनरक्षकः चक्रपाणि पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः शक्रभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः सार्क्ष्योऽध्यायः कल्पतरु विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारि पुण्डरीकाक्षो वनमाळी बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारी कृष्णकेशवः श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्महाविष्णुर्प्रभ विष्णुर्महेश्वरः